यज्ञं यज्ञेन यज्ञेन यज्ञं यज्ञम् अयजन्त अयजन्त यज्ञं यज्ञम् अयजन्त अयजन्त देवा देवा अयजन्त अयजन्त देवाः देवास्तानि तानि देवा देवास्तानि तानि धर्माणि धर्माणि तानि तानि धर्माणि धर्माणि प्रथमानि प्रथमानि धर्माणि धर्माणि प्रथमानि प्रथमानि आसन् आसन् प्रथमानि प्रथमानि आसन् आसन्निति आसन्न तेहा ते तेहा हा नाकं नाकं हा नाकं नाकं महिमानः महिमाना नाकं नाकं महिमानः महिमाना सचन्त सचन्त महिमाना महिमाना सचन्त सचन्त यत्र यत्र सचन्त सचन्त यत्र यत्र पूर्वे पूर्वे यत्र यत्र पूर्वे पूर्वे साध्या साध्या पूर्वे पूर्वे साध्याः साध्या सन्ति सन्ति साध्या साध्या सन्ति सन्ति देवा देवा सन्ति सन्ति देवाः देवा इति देवाः इति जटापाठः। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः पञ्चसन्धियुक्तो घनपाठः। यज्ञेन यज्ञं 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 यज्ञेन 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 यज्ञं यज्ञेन यज्ञं यज्ञं यज्ञेन यज्ञेन यज्ञम् अयजन्त अयजन्त यज्ञं यज्ञेन यज्ञेन यज्ञम् अयजन्त यज्ञम् अयजन्त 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 यज्ञं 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 यज्ञम् अयजन्त यज्ञम् अयजन्त अयजन्त यज्ञं यज्ञम् अयजन्त देवाः देवा अयजन्त यज्ञं यज्ञम् अयजन्त देवाः अयजन्त देवाः देवा देवाः देवा अयजन्त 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 देवाः अयजन्त देवा देवा अयजन्त अयजन्त देवास्तानि तानि देवा अयजन्त अयजन्त देवास्तानि देवास्तानि तानि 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 देवाः देवा देवाः देवास्तानि देवास्तानि तानि देवा देवास्तानि धर्माणि धर्माणि तानि देवाः देवास्तानि धर्माणि तानि धर्माणि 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 तानि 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 धर्माणि तानि धर्माणि धर्माणि तानि तानि धर्माणि प्रथमानि प्रथमानि धर्माणि तानि तानि धर्माणि प्रथमानि धर्माणि प्रथमानि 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 धर्माणि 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 प्रथमानि धर्माणि प्रथमानि प्रथमानि धर्माणि धर्माणि प्रथमानि आसन् आसन् प्रथमानि धर्माणि धर्माणि प्रथमान्यासन् प्रथमान्यासन् आसन् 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 प्रथमानि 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 प्रथमान्यासन् प्रथमान्यासन् आसन् प्रथमानि प्रथमान्यासन् आसन्निति आसन्न तेहा हा ते तेह तेहा ते तेह नाकं नाकं ते तेह नाकं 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 हा नाकं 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 महिमानः महिमाना नाकं नाकं महिमानः नाकं महिमाना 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 नाकं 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 महिमाना नाकं महिमाना महिमाना नाकं नाकं महिमाना सजन्त सजन्त महिमाना नाकं नाकं महिमाना सजन्त महिमाना सजन्त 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 महिमाना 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 सजन्त महिमाना सजन्त सजन्त महिमाना महिमाना सजन्त यत्र यत्र सचन्त महिमानः महिमानः सचन्त यत्र सचन्त यत्र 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 सचन्त सचन्त सुचन्त सचन्त यत्र सचन्त यत्र यत्र सचन्त सचन्त यत्र पूर्वे पूर्वे यत्र सचन्त सचन्त यत्र पूर्वे यत्र पूर्वे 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 यत्र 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 पूर्वे यत्र पूर्वे पूर्वे यत्र यत्र पूर्वे साध्याः साध्या पूर्वे यत्र यत्र पूर्वे साध्याः पूर्वे साध्याः साध्या साध्या
साध्याः साध्या पूर्वे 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 साध्याः पूर्वे साध्या साध्या पूर्वे पूर्वे साध्या सन्ति सन्ति साध्या पूर्वे पूर्वे साध्या सन्ति साध्या सन्ति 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 साध्याः साध्या साध्याः साध्या सन्ति साध्या सन्ति सन्ति साध्या साध्या सन्ति देवाः देवा सन्ति साध्याः साध्या सन्ति देवाः सन्ति देवाः देवा देवाः देवा सन्ति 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 देवाः सन्ति देवा देवा सन्ति सन्ति देवाः देवा इति देवाः